अध्यापकशाक्तीकरणशिल्पशालायाः चतुर्थं दिनम् अर्जुनमहाभागस्य प्रार्थनया सार्धनववादने समारब्धम्। भद्रं पश्येर्माक्षभिर्यजत्राः स्थिरैरङ्गैः सुष्ठुवांसस्तनूभिः। हरीश महाशयस्य नियन्त्रणे मूल्यविद्याभ्यासगणस्य सुभाषितालपनं प्रदर्शनं च अभवत्। पुस्तकं मित्रमव्ययं ज्ञानविज्ञानवर्धनं येन सन्दृश्यते यत्नात् यत्फलायोपकारकः। अनन्तरं समावेशितगणस्य आप्तवचनान्यपि अवादरन्। विज्ञानदीपेन संसारं वयं निर्वर्तते। अनन्तरं परिस्थितिविद्याभ्यासगणस्य संस्कृतबालकवितालपनम् अभवत्। ललिता भाषा सरला भाषा सुन्दरभाषा मम भाषा पठनं पठनं संस्कृतपठनं सुन्दरपठनं मम पठनं सुन्दरपठनं मम पठनम्। कक्ष्यायाः प्रथमकालांशे श्रीजितमहाशयेन समग्रासूत्रणं पाठासूत्रणं प्रवेशकप्रवर्तनं च कथं करणीयमिति विशदीकृतम्। तदनन्तरम् अडिस्थानसङ्ख्येषु तेषां चर्चां प्राचलत्। एकैकगणस्य अवतरणानन्तरं तस्य प्रवर्तनस्य अवलोकनमपि सर्वेषां भागभागित्वेन अभवत्। एवं पञ्चगणाः अपि उत्तमरीत्या अकुर्वन्। 11:30 जिषाभगिन्याः चायां पीत्वा द्वितीयकालांशः आरब्धः। सुजीष् महाशयेन कृत्रिमबुद्धिः इति तन्त्रांशस्य परिचयनकक्ष्या आरब्धः। पूर्वनिश्चितप्रकारेण एकैकसङ्घः एकतन्त्रांशस्य परिचयनम् अकरोत्। पठनबोधनसङ्घस्य अर्जुनः धातुषष्ट्यधिकत्रिशतम् अडोब् एक्स्प्रेस् इत्यादीनां तन्त्रांशानां परिचयनम् अकरोत्। एवं श्रीजितमहाशयः अष्टाध्याय्याः नववाण्याः च परिचयनं। ततः समावेशितविद्याभ्यासगणस्य शिबुमहाशयः शब्दरूपमालायाः मलयाळ एडिटर् इत्यादि तन्त्रांशस्य परिचयनं। लसिताभगिनी जीनाभगिनी वाजिताभगिनी च क्रमेण अमरकोश संस्कृत इन्शोट् वाचस्पत्यं गूगल् ट्रान्स्लेटर् इत्यादीनां तन्त्रांशानां परिचयनं च अकुर्वन्। अग्रिमकालांशे सुजीष् महाशयः चाट् GPT, लिनाडो, GID, जेमिनी, डिड्, गामा इत्यादीनां तन्त्रांशानां परिचयनम् उत्तमरीत्या अकरोत्। 1:30 मध्याह्नभोजनवेला आसीत्। अनन्तरं सुमधुरगानैः अस्मान् आनन्दितवन्तः लसिताभगिनी, जयकुमार् महाशयः, शिबुमहाशयः, कृष्णप्रिया भगिनी च। सुखमो देवी सुखमो देवी सुखमो देवी सुखमो सुखमो മണിമുറ്റത്താവണിപ്പന്തൽ മേലാത് പോലെ അടിയാരത്തമ്പിളിപ്പന്തൽ ചാലിതചക്രേ സുന്ദരമോഹിതഭാഷേയം മനസംസ്കരണ ചാലിതചക്രേ സുന്ദരമോഹിതഭാഷേയം. कक्ष्यायां पठनलक्ष्यप्राप्त्यर्थं विविधतन्त्राणि कथम् उपयोक्तुं शक्यते इति चर्चायाः अनन्तरं सुनीता भगिनी लिखितवर्णचिटिकां दत्त्वा निश्चलदृश्यं, नाटकं, संवादम्, अभिमुखं, चर्चा, नृत्याविष्कारः इत्यादि षड्घटान् रूपीकृत्य निश्चलदृश्यादि व्यवहाररूपेषु एकैकस्य
कीदृशीं नैपुणीं स्वायत्तीकर्तुं शक्यते इति चर्चा प्राचलत्। तस्यावतरणम् अवलोकनं च सम्यक् रीत्या अभवत्। अनन्तरं सर्वान् जागर्तुं श्रीजित् महाशयस्य गानक्रीडा सामोदं सर्वैः अकुर्वन्। शोणपिपीलिका പാദമരോഹതി ശോണപിപീലിക पादमरोहति शोणपिपीलिका നൈവ ഗച്ഛന്തി നൈവ ഗച്ഛന്തി नैव गच्छन्ति नैव गच्छन्ति നൈവ ഗച്ഛന്തി നൈവ ഗച്ഛന്തി नैव गच्छन्ति। अन्तिमकालांशे लिङ्गसमत्वम् अधिकृत्य उज्ज्वलचर्चां प्राचलत्। सर्वे भागभागित्वम् अकुर्वन्। ततः आवेदनपत्रावतरणानन्तरं देशीयगानं कृत्वा सपादपञ्चवादने कक्षायाः समापनम् अभवत्। धन्यवादः।